सदशाङ्कुलं पुरुष एवेदकं सर्वं यद्भूतयश्च भव्यम् उदामृतत्वशेषानः यथन्नेनातिरोहते एतावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यां ततन्दवे त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्य भवात् पुनः अतो विश्वं व्यक्रामत् शासनानशने अभि ॐ दधिक्रावर्णो अकारिजं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आजोगं जितार्षत् दध्यास्नपयामीः ॐ दधिक्रावर्णो अकारिजं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयोगं जितार्षत् दध्यास्नपयामीः ॐ दधिक्रावर्णो अकारिशं विष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयोगं चतार्षत् दध्यास्नपयामि।